सर्वेभ्यो नमो नमः। संस्कृतवर्गे हार्दं सुस्वागतम्। वर्गस्य प्रारम्भे वयं सर्वे सरस्वती स्तुतिं वदामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। इदानीं संस्कृते परिचयः कथं करणीयम् इति अभ्यासं कुर्मः। First, let us learn how to ask and tell names in Sanskrit. When we tell our name, we say Mama Nama. It means my name is. When asking a male, we ask Bhavatah Nama किम। पुरुषस्य कृते नाम एवं प्रष्टव्यं भवति। भवतः नाम किम इत्युक्ते व्हाट इज युवर नेम। तथैव स्त्रीलिंगवाचके व्हेन आस्किंग ए फीमेल देन वी से भवत्याः नाम किम। भवत्याः नाम किम इत्युक्ते व्हाट इज युवर नेम। पश्यतु इदानीं मम नाम अहं वदामि। मम नाम विठ्ठलः। भवतः नाम किं? भवत्याः नाम किं? भवतः नाम किं कस्य कृते प्रष्टव्यं भवति? पुरुषस्य कृते। भवत्याः नाम किं कस्याः कृते प्रष्टव्यं भवति? महिलायाः कृते, स्त्रीणां कृते। इदानीं पश्यतु, अत्र रामः अस्ति पुरुषः पुल्लिङ्गवाचकः, सीता अस्ति महिला स्त्रीलिङ्गवाचकः। पश्यन्तु, अत्र रामस्य कृते प्रश्नम् एवं भवति, भवतः नाम किं? तदा रामः वदति मम नाम रामः। इदानीं स्त्रीलिङ्गवाचके पश्यन्तु, स्त्रीलिङ्गवाचके भवत्याः प्रयोगः भविष्यति। भवत्याः नाम किं? तदा सीता वदति मम नाम सीता। इदानीं मम नाम वदामि। ऐ विल् टेल् मै नेम्। मम नाम विठ्ठलः। मम नाम विठ्ठलः। भवतः नाम किं? भवत्याः नाम किम्? इदानीं पश्यन्तु, अत्र आनन्दः अस्ति पुल्लिङ्गवाचकः। तस्य कृते प्रश्नम् एवं भवति, भवतः नाम किं? तदा आनन्दः वदति मम नाम आनन्दः। तथैव स्त्रीलिङ्गवाचके आरती अस्ति, तस्याः कृते प्रश्नम् अस्ति, भवत्याः नाम किं? तदा आरती वदति मम नाम आरती। इदानीं सर्वे वदन्तु स्वनाम यथा। मम नाम विठ्ठल। अग्रे गच्छामः। पितुः नाम कथं प्रष्टव्यं? पितुः नाम कथं प्रष्टव्यं? लेट अस लर्न हाउ टू आस्क फादर्स नेम। फॉर ए मेल, भवतः पितुः नाम इति प्रष्टव्यं भवति। अत्र गणेशस्य पिता अस्ति राकेशः। इदानीं गणेशः वदति मम पितुः नाम राकेशः। तथैव स्त्रीलिङ्गवाचके लता अस्ति। लतायाः कृते भवत्याः पितुः नाम किम् इति प्रष्टव्यं भवति। इदानीं लतायाः पिता अस्ति सुरेशः। तदा लता वदति मम पितुः नाम सुरेशः। इदानीं I will tell my father name. मम पितुः नाम तुकारामः। मम पितुः नाम तुकारामः। इदानीं प्रश्नं पृच्छामि, भवतः पितुः नाम किं? भवत्याः पितुः नाम किम्? इदानीं मातुः नाम कथं प्रष्टव्यम् इति अवगच्छामः। How to ask mother's name. Here also for male, भवतः मातुः नाम किं?
गणेशः अस्ति, गणेशस्य कृते मातुः नामस्य प्रश्नम् एवमस्ति, भवतः मातुः नाम किम् इति। इदानीं गणेशस्य माता अत्र अस्ति, तस्याः नाम अस्ति गीता। गणेशः वदति, गणेश विल् टेल्, मम मातुः नाम गीता। लता अस्ति, लतायाः कृते प्रश्नं भविष्यति, भवत्याः मातुः नाम किम्। इदानीं लतायाः माता अत्र अस्ति कविता। लता वदति, मम मातुः नाम कविता। इदानीं मम मातुः नाम अहं वदामि, ऐ विल् टेल् मै मदर् नेम्। मम मातुः नाम काशीबाई। मम मातुः नाम काशीबाई। भवतः मातुः नाम किम्। भवत्याः मातुः नाम किम्। इदानीं सर्वनाम प्रयोगः संस्कृते कथं भविष्यति इति अवगच्छामः। सः प्रयोगः दूरार्थे भविष्यति पुल्लिङ्गवाचके। सः दूरार्थे भविष्यति पुल्लिङ्गवाचके। सः इत्युक्ते हि। समीपार्थे भविष्यति एषः प्रयोगः। अत्र पुल्लिङ्गवाचके प्रश्नवाचकरूपेण आगच्छति कः। सः कः, एषः कः, हू इस् हि। तथैव स्त्रीलिङ्गवाचके दूरार्थे प्रयोगः भविष्यति सा। सा समीपार्थे भविष्यति एषा। अत्र स्त्रीलिङ्गवाचके प्रश्नार्थके भविष्यति का। सा का, एषा का, इट् मीन्स् हू इस् सी। इदानीं प्रथमपुरुषे एकः एव सर्वनामपदमस्ति अहम्। अहं सुनीलः, अहं सुनीता। इदानीं पश्यन्तु, क्रियापदानां परिचयं कुर्मः। पठति, लिखति, गच्छति, आगच्छति, धावति, खादति, क्रीडति, पश्यति, शृणोति, नमति। पुनः एकवारं पठति, लिखति, गच्छति, आगच्छति, धावति, खादति, क्रीडति, पश्यति, शृणोति, नमति। इदानीं वाक्यरचनाभ्यासं कुर्मः। सः कः, एषः कः, रामः कः, भीमः कः। इदानीं पश्यतु, कः पठति। सः पठति, एषः पठति, रामः पठति, भीमः पठति। तथैव कः लिखति, सः लिखति, एषः लिखति, रामः लिखति, भीमः लिखति। इदानीं कः गच्छति। सः गच्छति, एषः गच्छति, रामः गच्छति, भीमः गच्छति। इदानीं कः आगच्छति। सः आगच्छति, एषः आगच्छति, रामः आगच्छति, भीमः आगच्छति। इदानीं कः धावति। सः धावति, एषः धावति, रामः धावति, भीमः धावति। इदानीं पश्यतु, ईदृशी वाक्यानि सर्वेपि वक्तव्यं, वाक्यरचनाभ्यासं कर्तव्यं भवति। सर्वेपि अत्र वाक्यानि कथयन्तु, वाक्यानि रचयन्तु। इदानीम् अग्रे गच्छामः। सा, एषा, सीता, गीता। सा का, एषा का, सीता का, गीता का। इदानीं पश्यतु, सा का, हू इस् सी। का क्रीडति। सा क्रीडति, एषा क्रीडति, सीता क्रीडति, गीता क्रीडति। का खादति। सा खादति, एषा खादति, सीता खादति, गीता खादति। का पश्यति। सा पश्यति, एषा पश्यति, सीता पश्यति, गीता पश्यति। का शृणोति। सा शृणोति, एषा शृणोति, सीता शृणोति, गीता शृणोति। का नमति।
सा नमति, एषा नमति, सीता नमति, गीता नमति। अत्रापि सर्वेपि सर्वनाम तथा नामपदानि स्वीकृत्य वाक्यरचनाभ्यासम् एवं कुर्वन्तु। अग्रे गच्छामः। सः, सः कः, सः कः, सः छात्रः, छात्रः किं करोति, छात्रः किं करोति, छात्रः पठति। सः कः, सः प्राचार्यः, प्राचार्यः किं करोति, प्राचार्यः पाठयति। सः कः, सः वैद्यः, वैद्यः किं करोति, वैद्यः पश्यति। सः कः, सः सैनिकः, सैनिकः किं करोति, सैनिकः धावति। सः कः, सः वैद्यः, वैद्यः किं करोति, व्याधः, सः कः, सः व्याधः, व्याधः किं करोति, व्याधः हनति। सः कः, सः नरः, नरः किं करोति, नरः शृणोति। इदानीम् अत्र वाक्यानि पश्यन्तु। सः कः, सः छात्रः, सः किं करोति, सः पठति। सः छात्रः किं करोति, सः छात्रः पठति। एवं सर्वेपि वाक्यानि रचयन्तु। इदानीम् अग्रे गच्छामः। एषः प्रयोगः, एषः कः, समीपार्थे पुल्लिङ्गवाचके एष प्रयोगः भविष्यति। एषः कः, एषः चतुरः, चतुरः किं करोति, चतुरः आह्वयति। एषः कः, एषः धीवरः, धीवरः किं करोति, धीवरः गच्छति। एषः कः, एषः चालकः, चालकः किं करोति, चालकः पतति। एषः कः, एषः अर्चकः, अर्चकः किं करोति, अर्चकः अर्चति। एषः कः, एषः अध्यक्षः, अध्यक्षः किं करोति, अध्यक्षः मिलति। एषः कः, एषः आपणिकः, आपणिकः किं करोति, आपणिकः ददाति। अत्र वाक्यरचनाभ्यासं पुनः एकवारं पश्यन्तु। एषः कः, एषः चालकः, एषः कः, एषः चालकः, चालकः किं करोति, चालकः पतति। एषः चालकः किं करोति, एषः चालकः, एषः चालकः पतति। एवमेव सर्वेपि वाक्यरचनाभ्यासं कुर्वन्तु। धन्यवादः। नमो नमः।